षडौधानविजातपुञ्जातं धर्माय नमः। ॐ ज्ञानाय नमः। ॐ वैराग्याय नमः। ॐ ऐश्वर्याय नमः। ब्रह्मणे नमः। ॐ मध्ये महालक्ष्मी नमः। जपः सर्वत्र संस्कृति। ॐ भूर्भुवस्वः गणपति प्रहसर्गव्यादि मातृगणेभ्यो नमः। एष नानाविधं मृतभोजनैदं स्वाहा। अमृतं प्रस्तरणमसि स्वाहा। ग्रासमुद्रां च दर्शयति। ॐ प्राणाय स्वाहा। ॐ अपनाय स्वाहा। ॐ ज्ञानाय स्वाहा। ॐ उदनाय स्वाहा। ॐ समनाय स्वाहा। ॐ अमृतं पिधानमसि स्वधा। प्रमुखाय नमः। प्रमुखान्ते प्रत्याचमनियोगं सुधां हस्ते भुजङ्गदुर्भावदरखेतु पुष्पाणि गृहीत्वा ॐ विघ्नं हन्त निवारणैकतरणी विघ्नाटवी हव्यवाण विघ्न व्याळकुलाभिमान गरुड विघ्नेभ पञ्चानन विघ्नं तुङ्गगिरि प्रभेदनरपरि विघ्नाभदे रबाणवो विघ्नाघन प्रचण्ड पवन विघ्नेश्वर पातुरः। ॐ या श्रीः स्वयं सुकृतिनां भवनेश लक्ष्मीः पापात्मनां मृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनं प्रभवस्य लज्जा तां प्राणतः स्म परिपालय देवी विश्वम। ॐ गौरीतं सुभगे देवी सदा त्वं जयकारिणि सदा यज्ञ समारम्भे वरदा सुभगा भव। गणपति बृहस्पति अष्टादशमातृणे।